इयम् आकाशवाणी। सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचकः सागर पोखरेलः। आदौ मुख्य वार्ताः। प्रधानमन्त्रिणा नरेन्द्रमोदिना भारतीय रिजर्व बैंकस्य ग्राहक केन्द्रितस्य योजनाद्वयस्य आभाषीय माध्यमेन उद्घाटनं विहितम्। केन्द्रीय स्वास्थ्य मन्त्रालयेन अन्ताराष्ट्रिय आगमनार्थं नूतनाः दिङ्निर्देशाः विज्ञापिताः। राष्ट्रव्यापिनः सूच्यौषध अभियानस्य अन्तर्गतं देशे 79,10,100 कोटि जनेभ्यः सूच्यौषधानि प्रदत्तानि। तमिलनाडु प्रदेशे जलाप्लवेन वृष्टि प्रभावित क्षेत्रेषु रक्षा उपचार कार्याणि प्रचलन्ति। अपि च केन्द्र सर्वकारेण प्रोक्तं यत् एतस्मिन् वर्षे गुरुपर्वणः अवसरे 1,500 तीर्थयात्रिणः पाकिस्तानं गमिष्यन्ति। प्रियाः श्रोतारः, देशे कोविड महामारी संकटं इदानीमपि पूर्णतः न दूरीभूतम्। भवन्तः प्रार्थ्यन्ते यत् कोविड सूच्यौषधम् अवश्यमेव स्वीकुर्वन्तु। अनवधानतां नैवाचरन्तु, सहैव सुरक्षायाः उपायत्रयस्य संकल्पं स्वीकुर्वन्तु। मुखनासिकावरकं सन्धारयन्तु, सामाजिकदूरतां पालयन्तु, पाणिपादं च यथासमयं प्रक्षालयन्तु, औषधमपि सावधानतापि। वार्ताः विस्तरेण। प्रधानमन्त्रिणा नरेन्द्रमोदिना भारतीय रिजर्व बैंकस्य ग्राहक केन्द्रितस्य योजनाद्वयस्य आभाषीय माध्यमेन उद्घाटनं विहितम्। योजनाद्वयेषु खुद्रा प्रत्यक्ष योजना, एकीकृत बैंकिंग लोकपाल योजना वर्तेते। आभ्यां योजनाभ्यां निवेश संभावना वर्धिष्यते, अपि च निवेशकेभ्यः एकत्रित राशेः उपलब्धतायै सुलभता सुरक्षायुता च भविष्यति। श्रीमोदिना प्रोक्तं यत् खुद्रा प्रत्यक्ष योजनया लघु निवेशकेभ्यः सर्वकारीय प्रतिभूतिषु निवेशाय सौकर्यं भविष्यति। सहैव एकीकृत लोकपाल योजना एकं राष्ट्रं एकः लोकपालः सिद्धान्तस्य वास्तविकं रूपं प्रस्तौति। पुनश्च आभ्यां योजनाभ्यां बैंक ग्राहकाणां समस्यानां पूर्णतः समाधानं लभ्यते। अत्रावसरे प्रधानमन्त्रिणा एतदपि प्रोक्तं यत् सम्पूर्ण निवेशक परिप्रेक्ष्ये लघु निवेशकानां प्रयासाः सहयोगाश्च अत्यधिकाः महत्वपूर्णाः दृश्यन्ते। श्रीमोदिना उक्तं यत् अद्यावधि मध्यमवर्गीय जनेभ्यः, लघु व्यापारिभ्यः, वरिष्ठ नागरिकेभ्यः, लघु संचय कार्यकर्तृभ्यः सर्वकारीय प्रतिभूति आपणेषु निवेशाय म्यूचुअल फंड एवं जीवन बीमायाः माध्यमं स्वीकरणीयम् आसीत्। सम्प्रति सा व्यवस्था सरलीकृतास्ति। केन्द्रीय स्वास्थ्य मन्त्रालयेन अन्ताराष्ट्रिय आगमनार्थं नूतनाः दिङ्निर्देशाः विज्ञापिताः। नूतनैः दिङ्निर्देशानुसारैः यात्रिभिः यात्रायाः पूर्वं स्व उद्घोषणापत्रस्य आवेदनम् अनिवार्यरूपेण समर्पणीयं भविष्यति। इदम् आवेदनम् अन्तर्जालीय माध्यमेन AIR सुविधा पोर्टल www.newdelhiairport.in इत्यत्र करणीयम् अस्ति। तैः यात्रिभिः स्वस्य कोविड 19 नकारात्मक परीक्षणस्य RT-PCR इति प्रतिवेदनस्य प्रदानम् आवश्यकं भविष्यति। अवधेयास्पदमस्ति यत् परीक्षणं यात्रायाः द्वासप्ततिहोरायाः पूर्वमेव भवेत्। अत्र इदमपि निर्दिष्टं यत् 5 वर्षात् अल्पवयसां बालानां कृते नियमेषु शैथिल्यं भविष्यति। राष्ट्रव्यापिनः सूच्यौषध अभियानस्य अन्तर्गतं देशे 79,10,100 कोटि जनेभ्यः सूच्यौषधानि प्रदत्तानि। गतदिने 81,50,000 सूच्यौषधानि प्रदत्तानि। विगते अहोरात्रे देशे कोरोना संक्रमणस्य 12,000 नूतनानि प्रकरणानि पुष्टिंगतानि। तत्रैव 13,000 जनाः कोरोना संक्रमणात् विमुक्ताः जाताः। ह्यः कोविड संक्रमणस्य कारणात् मृत्युम् उपगतानां जनानां संख्या 115% आसीत्। केन्द्रीय स्वास्थ्य मन्त्री उक्तवान् यत् स्वस्थतामितेः प्रतिशतं सम्प्रति अस्ति 98.26। सः उक्तवान् यत् इयं स्वस्थतामितिः गतवर्षस्य
मार्च मासात् आरभ्य सर्वोत्तमा अस्ति। इदानीं देशे कोविड कारणात् संक्रमितानां रोगिणां संख्या 27,000+1,00,000 अस्ति। सा विगतेषु 67+दिवसेषु न्यूनतमा अस्ति। संस्कृतवार्तायाः संस्करणमिदं इदानीम् आकाशवाणीतः प्रसार्यते। सममेव कार्यक्रमोऽयम् आकाशवाण्याः अन्तर्जालपटले www.newsonair.com इत्यत्र अथ newsonair चलदूरभाषीयतन्त्रांशे अपि उपलब्धो भविष्यति। तमिलनाडुप्रदेशे निरन्तर प्रवर्तिता वृष्टिः अवरुद्धा। वृष्टिप्रभावितक्षेत्रेषु रक्षा उपचार कार्याणि प्रचलन्ति। तटबन्धेषु जलाशयेषु च विद्यमानं जलं निष्कास्यते। वृष्टिसम्बद्ध घटनासु मृतकाणां संख्या समेत्य 18 प्राप्तास्ति। एतदन्तराले मुख्यमन्त्रिणा एमके स्टालिन महोदयेन अद्य चेन्नई नगर निगमे 200 निःशुल्क चिकित्सा शिविराणाम् उद्घाटनं कृतम्। असौ वृष्टिप्रभावितक्षेत्रे चेंगलपेटू जनपदे निरीक्षणं करोति। केन्द्रसर्वकारेण प्रोक्तं यत् एतस्मिन् वर्षे गुरुपर्वणः अवसरे 15,000 तीर्थयात्रिणः पाकिस्तानं गमिष्यन्ति। विदेशमन्त्रालयस्य प्रवक्त्रा अरिन्दम बागची महोदयेन आशा प्रकटितास्ति यत् पाकिस्तानः श्रद्धालूनां यात्रां अटारी वाघा सीमाक्षेत्रात् सुगमतया सम्पादयिष्यति इति। श्रीवागची महोदयेन प्रोक्तं यत् धार्मिकस्थलानां यात्रायाः व्यवस्था भारत पाकिस्तान देशयोर्मध्ये विगत दशकेषु जातस्य द्विपक्षीय प्रोटोकल माध्यमेन कृतमस्ति। तीर्थयात्रिणां दलं अस्मिन् मासस्य 17 दिनांकात् 26 दिनांकं यावत् करतारपुर साहिब, दरबार साहिब, पंजा साहिब इत्येतेषु गुरुद्वारासु तीर्थाटनं करिष्यति। केन्द्रीय सर्वकारेण नवम्बर मासस्य 15 दिनांके वर्तिष्यमाणे भगवान बिरसा मुण्डा इत्यस्य जन्मजयन्तीं जनजातीय गौरव दिवस इति रूपेण परिपालनस्य निर्णयः स्वीकृतः। ध्यातव्यमस्ति यत् अखिले हि देशे जनजातीय समाजेन श्री बिरसा मुण्डा भगवान इति रूपेण पूज्यते। इदानीम् अयं दिवसः वीर जनजातीय स्वतन्त्रता सेनानीनां कृते समर्पितः अस्ति। अनेन भाविनः कालस्य जनाः तेषां राष्ट्रं प्रति त्यागं ज्ञास्यन्ति। नवदिल्ल्यां वार्ताहरान् सम्बोधयन् केन्द्रीय जनजातीय विषयाणां मन्त्री अर्जुन मुण्डा उक्तवान् यत् एतदर्थं प्रशासनेन साप्ताहिक कार्यक्रमस्य योजना कृतास्ति। अस्यां नवम्बर मासस्य 15 दिनांकतः 22 दिनांकपर्यन्तं जनजातीय जनानां संस्कृतेः उपलब्धिनां च इतिहासः स्मरणं करिष्यते। सः उक्तवान् यत् अस्मिन् अवधौ विविधाः कार्यक्रमाः आयोजयिष्यन्ते। आयोजनस्य श्रृंखलायां राज्यसर्वकाराणां समवायेन अपि विविधाः गतिविधयः करिष्यन्ते। अवसरेऽस्मिन् प्रधानमन्त्री मोदी एतत् सम्बद्ध विभिन्न कार्यक्रमेषु भागं निर्वक्ष्यति। अस्मिन् दिने श्रीमोदी संसद भवने स्थितस्य बिरसा मुण्डायाः प्रतिमायां श्रद्धाञ्जलिः प्रदास्यति। ततः परं झारखण्ड प्रदेशस्य रांचीनगरे आदिवासी नेतृणां कृते, स्वतन्त्रता सेनानीनां कृते अपि च भगवतः बिरसा मुण्डायाः कृते समर्पितस्य एकस्य संग्रहालयस्य उद्घाटनं विधास्यति। वार्तायाः अन्ते पुनरेकवारं मुख्यवार्ताः। प्रधानमन्त्रिणा नरेन्द्रमोदिना भारतीय रिजर्व बैंकस्य ग्राहक केन्द्रितस्य योजनाद्वयस्य आभासीय माध्यमेन उद्घाटनं विहितम्। केन्द्रीय स्वास्थ्य मन्त्रालयेन अन्ताराष्ट्रिय आगमनार्थं नूतनाः दिङ्निर्देशाः विज्ञापिताः। राष्ट्रव्यापिनः सूच्यौषध अभियानस्य अन्तर्गतं देशे 79,10,100,000,000,000 सूच्यौषधानि प्रदत्तानि। तमिलनाडुप्रदेशे जलाप्लवेन वृष्टिप्रभावितक्षेत्रेषु रक्षोपचारकार्याणि प्रचलन्ति। अपि च केन्द्रसर्वकारेण प्रोक्तं यत् एतस्मिन् वर्षे गुरुपर्वणः अवसरे 15,000+तीर्थयात्रिणः पाकिस्तानं गमिष्यन्ति इति वार्ताः।